अत्र समुपस्थितानां समेषां विदुषां हार्दं स्वागतम् अभिनन्दनं। पुनरेकवारं कारकप्रकरणम् अधिकृत्य तत्रापि यत्र क्रियाक्रियान्तरं प्रति विशेषणं भवति तत्र द्वयोः क्रिययोः यत्तावत् कर्मत्वं कर्तृत्वं तस्य कर्तृत्वस्य कर्मत्वस्य द्वेधा भानं संभवति, संसर्गतया भानं प्रकारतया भानं च। तत्र शब्दाध्यारवादिने संसर्गतया एव भानम् इति प्रोक्तमासीत्। अर्थाध्यारवादीनां वैयाकरणानां मते प्रकारतयापि भानं संसर्गतयापि भानम् इत्युक्तमासीत्। पश्य मृगो धावति पचति भवति इत्यत्र यथा पश्य मृगो धावति इत्यत्र धावनस्य दर्शनक्रियायां यत् कर्मत्वं प्रतीयते तत् कर्मत्वं संसर्गतया शब्दाध्यारवादिमते प्रतीयते। तन्मते बोधः भवति धावन विशिष्टं दर्शनं वैशिष्ट्यञ्च कर्मत्वसम्बन्धेन, कर्मत्वसम्बन्धेन अर्थात् स्वनिष्ठकर्मता निरूपकत्वसम्बन्धेन। वैयाकरणानां नये कर्मक्रियाभावसम्बन्धेन इति वक्तुं शक्यते। पचति भवति इत्यत्रापि पाकक्रियायाः भवनक्रियायां यत् कर्तृत्वं तस्य कर्तृत्वस्य द्वेधा प्रतीतिः भवितुमर्हति, संसर्गतया अथ च प्रकारतया। तत्र शब्दाध्यारवादिमते संसर्गतया एव प्रतीतिः, यतः तदवाचकस्य शब्दस्य अत्र अध्यारः न संभवति अयोग्यत्वात्। एवञ्च तन्मते पाकक्रिया विशिष्टं भवनं वैशिष्ट्यञ्च कर्तृत्वसम्बन्धेन, कर्तृत्वसम्बन्धेन अर्थात् स्वनिष्ठकर्तृता निरूपकत्वसम्बन्धेन। वैयाकरणनये क्रियाकर्तृभावसम्बन्धेन एवं वक्तुं शक्यते संसर्गतापक्षे। अर्थाध्यारवादिमते प्रकारत्वं संसर्गत्वम् उभयमपि संभवति कर्मत्वस्य कर्तृत्वस्य। संसर्गतया यदा तदा धावन विशिष्टं दर्शनम् एवं वक्तव्यं। यदा कर्मत्वम् अर्थाध्यारवादिनये प्रकारतया प्रतीयते तदा धावन कर्मकं दर्शनम् एवं रूपेण शाब्दबोधः अस्माभिः वक्तव्यः। इयमेव व्यवस्था पचति इत्यादिषु अपि वर्तते। अर्थात् पच धातुना फलस्यापि उपस्थितिः व्यापारस्यापि उपस्थितिः। एकस्तावत् पदार्थः फलरूपः पदार्थः धात्वर्थः, द्वितीयस्तावत् पदार्थः भवति व्यापारः। तस्मिन् व्यापारे विक्लित्य रूपस्य फलस्य द्वेधा अन्वयः वैयाकरणैः अङ्गीक्रियते। अनुकूलत्वम् अस्त्येव, किन्तु कर्मत्वेनापि विक्लित्य रूपस्य फलस्य पचधात्वर्थ क्रियायाम् अन्वयः, अर्थात् सर्वत्र धातुषु धात्वर्थस्य फलस्य कर्मत्वेन धात्वर्थ क्रियायां धात्वर्थ व्यापारे अन्वयः इति मतमस्ति। तस्य लाभः वर्तते, प्रयोजनं वर्तते। यदा विक्लित्य रूपं फलं कर्मत्वेन व्यापारे अन्वेति तदा फलं किं भवति? शोभनं पचति, अस्तोकं पचति इत्यादिषु स्थलेषु विक्लित्यादि फले अभेदेन अन्वितं यद् विशेषणं तस्माद् विशेषणात् द्वितीया विभक्तिर्जायते, अन्यथा तत्र द्वितीया न स्यात्। अतः द्वितीया संपादनं विक्लित्तेः कर्मत्वम् आवश्यकम्। कथञ्च तस्य कर्मता अत्र विवादः वर्तते, गतदिने अस्माभिः उक्तः। नैयायिकाः विक्लित्यादिरूपस्य फलस्य विशेषणानां कर्मत्वं क्लीवत्वम् एतद् उभयम् अर्थतः सिद्धम्, अतः वचनमिदं नापूर्वम् अपि तु सिद्धस्य अनुवादकम्। कुतः सिद्धम् इत्यत्र उक्तमपि मया। यथा विक्लित्यादिरूपस्य फलस्य फलतावच्छेदकेन समवायादिसम्बन्धेन आश्रयः, समवायसम्बन्धेन आश्रयः तण्डुलः भवति, अतः फलाश्रयत्वेन तस्य तण्डुलस्य कर्मसंज्ञा भवति। अतः तद्वाचकात् तण्डुलप्रातिपदिका द्वितीया विभक्ति जायते, अथवा कर्मणि या विभक्ति प्राप्ता सा विभक्तिर्भवति। अत्र तण्डुलं पचत् इत्यत्र द्वितीया द्वितीया भवति, तण्डुलस्य पाकः इत्यत्र द्वितीयां प्रबाध्य षष्ठी भवति, किन्तु कर्मणि विभक्ति जायते। अत्र यथा समवाय संबंधः
फलतावच्छेदकः सम्बन्धः तथैव सर्वत्र धातुषु तादात्म्यमपि फलतावच्छेदकः सम्बन्धः अङ्गीक्रियते। अर्थात् तात्म्येन फलस्य यः आश्रयः भवति तस्यापि कर्मसंज्ञा भवति इति परिष्कारे बहुधा प्रतिपादितम्। एवञ्च विक्लित्तिरूपं यत् फलं संयोगादिरूपं यत् फलं तत्फलं तादात्म्येन व्यपदेशिवद्भावेन वा स्वस्मिन्नपि तिष्ठति। अतः स्वस्यापि अर्थात् फलस्यापि फलाश्रयत्वात् कर्मसंज्ञा भवति। अतः विक्लित्तिः कर्मकारकम् तच्च कारकं व्यापारे अन्वेति। तत्र विक्लित्तिरूपस्य फलस्य कर्मसंज्ञकस्य व्यापारे यत् कर्मत्वं प्रतीयते तच्च कर्मत्वं शब्दाध्यारवादिमते संसर्गतया भासते। अर्थात् तन्मते बोधः भवति विक्लित्ति विशिष्टः व्यापारः वैशिष्ट्यञ्च कर्मत्व संबंधेन अथवा स्वनिष्ठकर्मता निरूपकत्व संबंधेन। मन्मते विक्लित्ति विशिष्टः व्यापारः केन संबंधेन क्रियाकर्म भाव संबंधेन। एवमेव वैयाकरणैः संबंधस्य स्वरूपं सर्वत्र उच्यते। किन्तु नैयायिकानां मते कर्मत्वेन अन्वयः कर्मत्वं तु विक्लित्तिरूपे फले अनियोगिनी कर्मत्वं नास्ति व्यापारे। अतः कर्मत्वेन अर्थात् स्वनिष्ठकर्मता निरूपकत्व संबंधेन स्वं विक्लित्तिरूपं फलं तन्निष्ठा या कर्मता तन्निरूपकः व्यापारः निरूपकत्वं व्यापारे। अतः अनियोगीभूतः यस्तावत् व्यापारः तद्वृत्तिः धर्मः स्वनिष्ठकर्मता निरूपकत्वम्। एवञ्च संसर्गता पक्षे विक्लित्ति विशिष्टः व्यापारः वैशिष्ट्यञ्च कर्मत्व संबंधेन एवं बोधः। यदा अर्थाध्यारवादः तदा उभयथापि बोधः। प्रकारता पक्षे विक्लिति कर्मकं पचनमिति बोधः विक्लित्ति कर्मकः व्यापारः इति बोधः। संसर्गता मते तथा एव बोधः कर्मत्व संबंधेन विक्लित्ति विशिष्टः व्यापारः। एवं बोधे वैलक्षण्यं सर्वदा प्रतिपाद्य अस्माभिः वक्तव्यम्। इदानीं किं भवति विक्लित्ति रूपं यत् फलं वर्तते पचति इत्यत्र तच्च फलं कर्म अनुक्तमस्ति। पचति इत्यत्र धातो विहितः ति प्रत्ययः कर्तरि। अतः कर्तुरभिधानं विक्लित्ति रूपस्य फलस्य कर्मणः तावत् अनभिधानम्। अनुक्तत्वात् विक्लित्ति रूप कर्मवाचकः यः धातुः अथवा पचतीति तिङन्तं तस्मात् द्वितीयया भाव्यं किन्तु द्वितीया न जायते अयोग्यत्वात् अप्रातिपदिकत्वात् इयं स्थितिः। किन्तु तस्मिन् पचधात्वर्थे विक्लित्ति रूपे फले कर्मसंज्ञके यदा अभेदान्वयी कश्चन पदार्थः वर्तते अस्तोकादि तदा अस्तोकादिः पदार्थः अपि कर्मकारकः कर्मसंज्ञकः भवति कर्मकारकं भवति। एवञ्च अत्र कर्मकारकम् अनुक्तम् अनुक्तत्वात् योग्यत्वाच्च तस्मात् द्वितीया विभक्तिर्जायते। तत्रापि तत्र विक्लित्ति रूपं फलम् असत्त्वभूतं धातुपस्थाप्यं धातुवाच्यम् एतावता द्वित्वादि संख्यायाः तत्र प्रतीतिर्न भवति इति कृत्वा द्वितीयायाः द्विवचनं बहुवचनं न भवति अपितु द्वितीयायाः एकवचनम्। अथ च सामान्ये नपुंसकं यतः धात्वर्थक्रियायां लिङ्गमपि नास्ति असत्त्वभूतं तत्र उच्यते असत्त्वरूपा क्रिया धातुना प्रत्याय्यते अतस्तत्र द्वितीयायाः एकवचनमेव अथ च नपुंसकलिङ्गमेव भवति। एवञ्च अस्तोकं पचति इति रूपं जायते इति तत्र मूले उक्तमासीत् तदेव गद्दिने आसीत्। पचतीत्यादौ धातुपात् फलस्यापि इत्थमेव मतभेदेन व्यवस्था। अतएव तत्समानाधिकरणे शोभनं पचतीत्यादौ द्वितीयैकवचन उत्पत्तिः। अतएव शोभनं पचतीत्यत्र द्वितीयायाः उत्पत्तिः। एवमेव ज्योतिष्टोमेन यजेत् इत्यादौ तृतीयोत्पत्तिश्च संगच्छते। ज्योतिष्टोमेन यजेत् अत्र धात्वर्थः यागरूपं फलं भावनायां करणत्वेन अन्वेति इति गतदिने अस्माभिः प्रतिपादितम्। अतः यजेत् इति पदेन यागकर्णिका भावना इति बोधः जायते। तत्र करणीभूतः करणसंज्ञकः यस्तावत् यागः तद्वाचकः धातुः तस्मात् तृतीया न भवति अप्रातिपदिकत्वात्। किन्तु तस्मिन् धात्वर्थे यागे अभेदेन अन्वितः यस्तावत् ज्योतिष्टोम पदार्थः तद्वाचकं प्रातिपदिकं वर्तते तत्र तृतीयायाः योग्यता इति कृत्वा तत्र तृतीया विभक्तिः भवति। अतएव ज्योतिष्टोमेन यजेत
इत्यत्र तृतीया विभक्ति दृश्यते एवं ग्रंथकर्त्रा प्रतिपादितम्। किमर्थम् अस्माभिः अयं विषयः पुनरेकवारम् उत्थापितः कारणमस्ति। अत्र किञ्चित् प्रतिपादनीयम्। अत्र एका व्यवस्था वर्तते। इमे वदन्ति केचन, भैरवी टीकायां दत्तं वर्तते, भवतां कदाचित् ध्यानं गच्छति न वा गच्छति, अहं प्रतिपादयामि। विदुषां सम्बन्धेनैव अन्वयः क्रियतां, कर्मत्व सम्बन्धेन अन्वयः कथं क्रियते, आवश्यकता नास्ति। अस्तोकं पचति इति रूपं तु तत्र विक्लित्ति रूपस्य फलस्य कर्मत्वमन्तरापि सेत्स्यति। कथं सेत्स्यति इति प्रश्ने ते शङ्काकर्तारः वदन्ति, अयि भो एवमस्ति। तत्र विक्लित्ति रूपं फलम् अनुकूलत्वेन व्यापारे अन्वितं, किन्तु विक्लित्ति रूपं फलं तावत् धातुवाच्यम् असत्त्वभूतं, तत्र लिङ्गविशेषः संख्याविशेषः नास्ति। तत्र विक्लित्ति रूपे फले अभेदेन अन्वितः पदार्थः अस्तोक पदार्थः, अतः तत्रापि लिंगम संख्या च नास्ति। यत्र लिंग विशेषः न भवति, संख्या विशेषः न भवति, तत्र औत्सर्गिकम् एकवचनं नपुंसकं च जायते। एवञ्च अस्तोक शब्दात् प्रथमायाः एकवचनं नपुंसकं यदा क्रियते तदापि अस्तोकम् इत्येव रूपम्। अतः यदि अस्तोकं पचति इति रूपं प्रथमायाः एकवचनेन सिद्ध्यति, तर्हि विक्लित्ति रूपस्य फलस्य तादात्म्येन फलाश्रयत्वम् आदाय कर्मत्वं विधाय अस्तोकादिपदात् द्वितीयायाः एकवचनं यत् साध्यते तदिदानीं निष्प्रयोजनम् अनर्थकं कस्यचित् आशंका वर्तते। ताम् आशंकां तत्र पुरस्कृत्य भैरवीकारः सम्यक् उत्तरं दत्तवान्। स वदति, यदि अस्तोकं पचति इत्यत्र विक्लित्ति रूपे फले सामानाधिकरणेन अन्वयात् प्रथमायाः एकवचनम् औत्सर्गिकं नपुंसकं यदा क्रियते तदा अस्तोकं पचति इत्यत्र तु निर्वाहः भवति, किन्तु अन्यत्र निर्वाहः नास्ति। कुत्र? एकं सूत्रमस्ति, अहं भवतां कृते वदामि। यथा सूत्रमस्ति सपूर्वायाः प्रथमायाः विभाषा, इदम् एकं सूत्रम्। अपरञ्च सूत्रं वर्तते त्वामौ द्वितीयायाः। अत्र कः भेदः? प्रथमं यत् सूत्रमस्ति तद् वदति द्वितीयान्तं यत् पदं त्वां माम् इत्यनयोः स्थाने नित्यमेव त्वा आदेशः मा आदेशः भवति। तद् बाधकं सूत्रं वर्तते सपूर्वायाः प्रथमायाः विभाषा। यदि प्रथमान्तं पूर्वं प्रथमान्तं पदं पूर्वं वर्तते, ततः परं यदि द्वितीयान्तं त्वां माम् एकवचनं यदि वर्तते, तदा विकल्पेन त्वा इति आदेशः मा इति आदेशः भवति। इयमत्र स्थितिः वर्तते। यदि प्रथमान्तं पदं पूर्वं भवेत् तदा त्वां माम् इत्यनयोः द्वितीयान्तस्य एकवचनस्य तत्र विकल्पेन त्वादेशः मा आदेशः। यदि पूर्वं प्रथमान्तं पदं नास्ति तदा त्वां माम् इत्यनयोः स्थाने नित्यमेव त्वादेशः मादेशः इति स्थितिर्वर्तते। एकं वाक्यम् अत्र भवतापि लेखनीयं, यथा अनेन दत्तं निपुणस्त्वं पचसि मृदु त्वा राजा द्रविणेन योजयति। पश्यतु, अत्र निपुणस्त्वं पचसि मृदु, अत्र मृदु इति क्रियाविशेषणं प्रयोगस्तावत् अनन्तरं वर्तते मृदु त्वा राजा द्रविणेन योजयति। अत्र मृदु इति पदं यदि द्वितीयान्तं भवति तदा त्वाम् इत्यस्मात् पूर्वं प्रथमान्तं पदं नास्ति इति कृत्वा इदानीं सपूर्वायाः प्रथमायाः विभाषा इति सूत्रं न प्रवर्तते। मृदु इति द्वितीयान्तं यत् पदं तस्मात् परस्य एकवचनान्तस्य त्वाम् इत्यस्य स्थाने नित्यमेव त्वादेशः त्वामौ द्वितीयायाः इति सूत्रेण भवति। अतः यदि भवता मृदुपदात् प्रथमायाः औत्सर्गिकम् एकवचनं नपुंसकत्वं च अङ्गीक्रियते तदा तत्र त्वादेशः विकल्पेन स्यात्। इष्यते नित्यम्, अतः अत्र नित्यमेव त्वादेशः भवेत् इति कृत्वा मृदु शब्दात्
द्वितीया विभक्ति अर्थात द्वितीयायाः एकवचनम् इष्यते, प्रथमा नेष्यते। अतः अस्तोकम् इत्यत्र प्रथमायाः एकवचनं नावश्यकम्, अपितु द्वितीया एव वक्तव्या। सा च द्वितीया कथं सिद्ध्यति? तत्र उत्तरद्वयमेव भवितुमर्हति। क्रियाविशेषणानां कर्मत्वं क्लीवत्वं च इति अपूर्वं वचनम् अङ्गीक्रियताम्, अथवा तादात्म्यमपि फलतावच्छेदक संबंधः भवति इति अङ्गीक्रियताम्। यदा तादात्म्येन फलाश्रयस्यापि कर्मसंज्ञा विधीयते तदा लाघवमस्ति इति कृत्वा विक्लिप्तिरूपं यत् फलं तत्फलं स्वस्मिन् तादात्म्येन तिष्ठति। तादात्म्येन फलाश्रयस्यापि कर्मसंज्ञां विधाय तत्सामानाधिकरणेन अन्वितं यद् विशेषणं तस्माद् विशेषणात् द्वितीयायाः एकवचनं साधनीयम्। अतएव अत्र प्रायेण वयं न विचारयामः। किं भवति प्रायेण किं भवति यत् अत्र सर्वदा अयं विचारः न क्रियते। यद्यपि अस्तोकं पचति अत्र द्वितीयायाः एकवचनं भवेत्, प्रथमायाः एकवचनं वा भवेत्, सर्वथापि अस्तोकं पचति इति भवितुमर्हति। कस्याश्चित् बालिकायाः इदानीं सन्देशः आगच्छति। इदानीं भवत्याः कृते उच्यते अत्र सभापति शर्ममहोदयेन सम्पादितः सभापति शर्मोपाध्यायेन अयं ग्रन्थः भवत्या अवलोकनीयः। अस्तु एवं व्यवस्था वर्तते। अतः अत्र अस्माभिः विक्लिप्तिरूपस्य फलस्य फलाश्रयत्वात् कर्मसंज्ञां विधाय इदानीम् अस्तोकं पचति इत्यादिषु द्वितीयायाः साधनं विधेयम्। अत्र प्रसंगात् इदमपि उच्यते, तो हि पुनः प्रसंगः अन्यः भवति। अतः यद् वक्तव्यम् अत्रैव इदानीम् उच्यते। एभिरुच्यते यथा पचति इत्यत्र विक्लिप्तिरूपस्य फलस्य व्यापारे विशेषणता भवति। सा च विशेषणता सा च प्रकारता द्वेधा वक्तुं शक्यते। संबन्धद्वयेन उच्यते, अनुकूलत्व संबंधेन कर्मत्व संबंधेन। यत्र कर्म प्रत्ययस्थलं यत्र कर्म प्रत्ययस्थलम् अस्ति तत्र व्यापारस्य फले विशेषणत्वं। यथा पक्वः ओदनः। पक्वः ओदनः इत्यत्र पक्वः इत्यत्र किं भवति? पच धात्वर्थः व्यापारः जन्यत्व संबंधेन विक्लिप्तिरूपे फले अन्वेति। एवंच व्यापारजन्या या विक्लिप्तिः पुनश्च विक्लिप्तिः तप्रत्ययार्थे आश्रये अन्वेति समवायेन। एवंच अर्थः भवति व्यापारजन्या या विक्लिप्तिः तदाश्रयः पुनः तप्रत्ययार्थस्य आश्रयस्य अभेदेन तण्डुलपदार्थे अन्वयः। अतः पक्वः तण्डुलः इत्यत्र सर्वेषां मते प्राचां नव्यानाम् उभयेषां मते बोधः भवति व्यापारजन्या या विक्लिप्तिः तदाश्रयः यः तद अभिन्नः तण्डुलः। अर्थात व्यापारजन्य विक्लिप्त्याश्रयाभिन्नः ओदनः इति शाब्दबोधः पक्वः ओदनः पक्वः तण्डुलः इत्यस्माद् वाक्यात् जायते। इदानीम् इदं वक्तव्यं, तत्र पचति इत्यत्र विक्लिप्तिरूपं फलं यथा अनुकूलत्व संबंधेन व्यापारे अन्वेति अथ च कर्मत्व संबंधेन व्यापारे अन्वेति, तथैव पक्वः तण्डुलः इत्यत्र व्यापारः जन्यत्व संबंधेन विक्लितौ अन्वेति। तुल्यन्यायेन यथा किं भवति फलस्य कर्मत्वं तथैव व्यापारस्य कर्तृत्वम् अङ्गीक्रियते। अतः पक्वः तण्डुलः इत्यत्र व्यापार कर्तृका विक्लिप्तिः इति बोधः, अथवा कर्तृत्व संबंधेन व्यापार विशिष्टा विक्लिप्तिः एवं रूपेण अत्र बोधः। अर्थात तत्र संबंधद्वयेन बोधः। कथं बोधः? व्यापार विशिष्टा विक्लिप्तिः वैशिष्ट्यञ्च जन्यत्वेन कर्तृत्वेन च। एतदुभय संबंधेन व्यापारस्य वैशिष्ट्यं विक्लितौ प्रतीयते। एवं ग्रंथकारस्य शब्दरत्नकारस्य अभिप्रायः वर्तते। पुनः अत्र किं भवति?
अत्र मध्ये कस्यचित् दूरवाणी। पुनः अतएव लिखितं शब्दरत्ने अपिना पक्वः इत्यादौ व्यापारस्य संग्रहः, अर्थात पचत इत्यत्र विक्लित्ति रूपं फलं यथा कर्मत्व संबंधेन व्यापारे अन्वेति तदवत् धात्वर्थः व्यापारः पक्वः इत्यत्र कर्म प्रत्ययस्थले विक्लित्ति रूपे फले कर्तृत्व संबंधेन अन्वेति। किन्तु अत्र एकः विचारः अस्ति भवतां सर्वेषां कृते। सः विचारः अस्ति कः? इदानीम् अस्माभिः विचारणीयः विचारः वर्तते। पश्यतु, पचति इत्यत्र यदा अस्तोक इत्यस्य प्रयोगः तदा सामानाधिकरणे अस्तोकं पचति इति रूपं भवति। तथैव इदानीम् अस्तोकेन शोभनेन पक्वः इति प्रयोगः भवितुम् अर्हति न वा? यथा विक्लित्ति रूपे फले विक्लित्ति रूपे कर्मकारके अभेदेन अन्विते अस्तोकम् इत्यत्र द्वितीयायाः एकवचनं तद्वदेव पक्वः तण्डुलः इत्यत्र धात्वर्थः व्यापारः यदा कर्तृत्वेन विक्लित्ति रूपे फले अन्वेति तदा तस्मिन् धात्वर्थे अभेदेन अन्विते शोभन पदार्थे तदवाचक प्रातिपदिके तृतीया कथन न भवति। अतः शोभनेन पक्वः तण्डुलः इति प्रयोगः स्यात्। अर्थात शोभना भिन्नः यः अधिश्रयणादि व्यापारः तज्जन्या या विक्लित्तिः तदाश्रया भिन्नः तण्डुलः इत्याकारकः शाब्दबोधः जायतां कथं न जायते इति प्रश्नः। तदा अत्र उक्तं भवेन्न अत्र तृतीया क्रियतां। यथा स्तोकं पचति इति प्रयोगः तथा शोभनेन पक्वः इत्यपि प्रयोगः जायतां। तदा उच्यते न एवं करणे कर्तृकर्मणोः कृति इति सूत्रस्थः शेखरग्रन्थः विरुध्येत। तत्र शेखरकृता एकां शङ्कां विधाय तस्याः शङ्कायाः समाधानं दत्तं। का च शङ्का किञ्च समाधानं गतदिनेऽपि अस्माभिः प्रतिपादितः। तैः तत्र शङ्का कृता अस्तोकं पाकः अस्तोकं पचति इत्यत्र तिङन्तस्थले कर्मणि यथा द्वितीया भवति अस्तोकमिति तथैव अस्तोकं पाकः कृदन्तप्रयोगे अस्तोकम् इत्यत्र कर्मणि द्वितीया इति सूत्रेण प्राप्तां द्वितीयां प्रबाध्य षष्ठी कुतो न जायते। यथा जगतः कर्ता पश्यतु हरिः जगत् करोति करोति इति तिङन्तप्रयोगे जगत् इत्यत्र द्वितीया, हरिः संसारं करोति संसारम् इत्यत्र द्वितीया, संसारस्य कर्ता हरिः। यदा कर्तृ कृदन्तप्रयोगः तदा संसारस्य इत्यत्र कर्मणि षष्ठी भवति। तथैव अस्तोकं पचति तिङन्तप्रयोगे अस्तोकम् इत्यत्र कर्मणि द्वितीया इति सूत्रेण यथा द्वितीया भवति तथैव अस्तोकं पाकः इत्यत्र कृदन्तप्रयोगे अत्र अस्तोकस्य पाकः इति कुतो न भवति इति शङ्कायां समुत्पन्नायां समाधानं वक्ति शेखरकारः नागेशः किं वक्ति। कर्तृकर्मणोः कृति इत्यत्र कर्तृसाहचर्यं ग्राह्यं। कर्ता सर्वदा क्रियायां भेदा अन्वयी एव प्राप्यते। अतः कर्मापि यत्र षष्ठी वक्तव्या भेदा अन्वयी एव कर्म ग्राह्यम्। अस्तोकं पाकः इत्यत्र यत् कर्मकारकम् अस्तोक पदार्थः तच्च कर्मकारकं नैव भेदान्वयी अपितु अभेदान्वयी। अतएव अभेदान्वयिनी कर्मणि षष्ठी न भवति अपितु द्वितीया एव भवति इति शेखरकृता तत्र प्रतिपादितं विद्यते। यदि शोभन पदार्थस्य धात्वर्थे व्यापारे अभेदान्वयः व्यापारस्य च विक्लिन्तिं प्रति कर्तृत्वम् उच्यते तदा यत् शेखरकृता प्रतिपादितं सर्वत्र कर्ता धात्वर्थे भेदान्वयी एव प्राप्यते तस्य असंगतिर्भवति। कुतः शोभनेन पक्वः इत्यत्र कर्ता शोभन रूपः कर्ता अथवा व्यापार रूपः कर्ता विक्लित्ति रूपे धात्वर्थे अभेदान्वयी अत्र प्राप्तः। अतः शेखर ग्रन्थस्य असंगतिर्भवति। एतावता शोभनेन पक्वः अयं प्रयोगः इष्ट एव इति वक्तुं न शक्यते। अतः किं कर्तव्यं तदा ते वदन्ति अयं विचारः मया नूतनः नोप्रोच्यते न उच्यते अपितु भैरवी टीकायां वर्तते। भवतां कदाचित् तत्र दृष्टिर्न भवेत्
केवलम् अहं दृष्टिं तत्र नयामि, तावदेव अस्माकं प्रयोजनं। किमस्ति तत्र समाधानं दीयते। तत्र नव्यानां नैयायिकानां मतम् अथ च प्राचां वैयाकरणानां मतं समानं। धातोः फले व्यापारे खण्डशक्तिः अङ्गीक्रियते प्राचीनैः वैयाकरणैः नव्यैश्च गदाधर प्रभृतिभिः नैयायिकैः। धातोः अनायात्या अगत्या फले व्यापारे च खण्डशक्तिः इति वचनं तत्र तत्र उच्यते। किन्तु नव्याः वैयाकरणाः किं वदन्ति? धातौ शक्तिद्वयं तत्र फल विशिष्टे व्यापारे व्यापार विशिष्टे फले। अतः पक्वः तण्डुलः इत्यत्र फलस्य व्यापारस्य च पृथग् उपस्थितिर्नास्ति, अपितु व्यापार विशिष्टं फलं व्यापारजन्यं फलम् एकः एव अर्थः उपस्थितः भवति। एवं सति यदा विशिष्टस्य अर्थस्य उपस्थितिः धातुना जायते तदा व्यापारः पक्वः इत्यत्र प्रकारीभूतः पदार्थैकदेशः पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन। अतः शोभनेन पक्वः अयं प्रयोगः तदा स्यात् यदा शोभन पदार्थस्य धात्वर्थैकदेशे पदार्थैकदेशे व्यापारे अभेदान्वयः स्यात्। किन्तु अस्माभिः पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति उच्यते। अतः अत्र